श्रीगणेशाय नमः। अथ श्री ऋणमोचनमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः, स्थिरासनो महाकायः सर्वकर्मविरोधकः, लोहितो लोहिताक्षस्य सामगानां कृपाकरः, धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः, अंगारको यमस्यैव सर्वरोगापहारकः, वृष्टिकर्ता अपहर्ता च सर्वकामफलप्रदा। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं, कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः, न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकमहाभाग भगवन् भक्तवत्सलः, त्वां नमामि ममामयेश। अंगारकमहाभाग भगवन् भक्तवत्सलः, त्वां नमामि ममामेश। मृणमासो विनाशय ऋणरोगादिदारिद्र्यं, ये चान्येऽपमृत्यवः, भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः, तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा, तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः, ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतं, महतीं श्रियमवाप्नोति यः परो धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः, स्थिरासनो महाकायः सर्वकर्मविरोधकः, लोहितो लोहिताक्षस्य सामगानां कृपाकरः, धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः, अंगारको यमस्यैव सर्वरोगापहारकः, वृष्टिकर्ता अपहर्ता च सर्वकामफलप्रदा। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं, कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः, न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकमहाभाग भगवन् भक्तवत्सलः, त्वां नमामि ममामयेश। अंगारकमहाभाग भगवन् भक्तवत्सलः, त्वां नमामि ममामेश। मृणमासो विनाशय ऋणरोगादिदारिद्र्यं, ये चान्येऽपमृत्यवः, भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः, तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा, तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि
त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अंगारको यमस्यैव सर्वरोगापहारकः वृष्टिकर्ता अपहर्ता च सर्वकामफलप्रदा एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्य तत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सलः त्वां नमामि ममामयेश अंगारकमहाभाग भगवन् भक्तवत्सलः त्वां नमामि ममामेश मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अंगारको यमस्यैव सर्वरोगापहारकः वृष्टिकर्ता अपहर्ता च सर्वकामफलप्रदा एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्य तत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सलः त्वां नमामि ममामयेश अंगारकमहाभाग भगवन् भक्तवत्सलः त्वां नमामि ममामेश मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षणात्
विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतं। महतीं श्रियमवाप्नोति यपरो धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताक्षस्य सामगानां कृपाकरः। धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः। अङ्गारको यमस्यैव सर्वरोगापहारकः। वृष्टिकर्ता अपहर्ता च सर्वकामफलप्रदा। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सलः त्वां नमामि ममामयेश। अङ्गारकमहाभाग भगवन् भक्तवत्सलः त्वां नमामि ममामेश। मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतं। महतीं श्रियमवाप्नोति यपरो धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताक्षस्य सामगानां कृपाकरः। धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः। अङ्गारको यमस्यैव सर्वरोगापहारकः। वृष्टिकर्ता अपहर्ता च सर्वकामफलप्रदा। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सलः त्वां नमामि ममामयेश। अङ्गारकमहाभाग भगवन् भक्तवत्सलः त्वां नमामि ममामेश। मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा।
अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतितो भूमिनन्दनः अंगारको यमस्यैव सर्वरोगापहारकः वृष्टिकर्ता अपहर्ता च सर्वकामफलप्रदा एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्य तत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सलः त्वां नमामि ममामयेश अंगारकमहाभाग भगवन् भक्तवत्सलः त्वां नमामि ममामेश मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा।